श्री गणेशाय नमः। अथ श्री गोवर्धनाष्टकम्। गुणातीतं परं ब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिं। गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिं। नानाजन्मकृतं पापं दहेतूलं हुतासनः कृष्णभक्तिप्रदं सस्वद्वन्दे गोवर्धनं गिरिं। सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिं। स्वरूपं स्वस्तिकासीनं सुनासाग्रं प्रतीक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिं। विश्वरूपं प्रजाधीशं वल्लवी वल्लभप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिं। आनन्दकृत्सुराशीष कृतसंहारभोजनं महेन्द्रमदहन्तारं वन्दे गोवर्धनं गिरिं। कृष्णलीलारसाविष्टं कृष्णात्मानं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिं। गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः। इदं श्रीमद्घनश्याम नन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य क्रतुर्विजयतेतराम्। अथ श्रीदामोदराष्टकम्। दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः। उलूखलेन संबद्धा उदरेऽपि च वन्दनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये। यमुलार्जुनयोत्पाट्य नलपूवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम्। हृङ्गयञ्च समागच्छन् अङ्गणे यशोदागतः पालायन् परं देवं दामोदरं नमाम्यहम्। उलूखलोपर्यारोह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम्। दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरिकं तं दामोदरं नमाम्यहम्। दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकम् तेन तं संस्मरे नित्यं भवबन्धविमुक्तये। यशोदायष्टिकां धृत्वा भीषयन्ती भयापहं भयभीताय कृष्णाय दामोदराय ते नमः। दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धं निर्मुक्ता यान्ति तं परमं पदम्। अथ श्री गोवर्धनाष्टकम्। गुणातीतं परं ब्रह्म
व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिं गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिं नानाजन्मकृतं पापं दहेतूलं हुतासनः कृष्णभक्तिप्रदं सस्वद्वन्दे गोवर्धनं गिरिं सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिं स्वरूपं स्वस्तिकासीनं सुनासाग्रं प्रतीक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिं विश्वरूपं प्रजाधीशं वल्लवी वल्लभप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिं आनन्दकृत्सुरासीस कृतसंहारभोजनं महेन्द्रमदहन्तारं वन्दे गोवर्धनं गिरिं कृष्णलीलारसाविष्टं कृष्णात्मानं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिं गोवर्धनाष्टकमिदं यः पठेद्भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्याम नन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य रथविजयतेतराम् अथ श्रीदामोदराष्टकम् दामोदराय कृष्णाय करे वंशीधराय च उदरे दामवद्धाय बालकृष्णाय ते नमः उलूखलेन संबद्धा उदरेऽपि च वन्दनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये यमुलार्जुनयोत्पाट्य नलकूवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम् हृङ्गयं च समागच्छन् अङ्गणे यशोदाग्रतः पालायन् परं देवं दामोदरं नमाम्यहम् उलूखलोपयारोह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम् दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरिकं तं दामोदरं नमाम्यहम् दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकम् तेन तं संस्मरे नित्यं भवबन्धविमुक्तये यशोदायष्टिकां धृत्वा भीषयन्ती भयापहं भयभीताय कृष्णाय दामोदराय ते नमः दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धं निर्मुक्ता यान्ति तं परमं पदम् अथ श्रीगोवर्धनाष्टकम् गुणातीतं परं ब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिं गोलोकाधिपतिं कृष्ण
विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिं नानाजन्मकृतं पापं दहेतूलं हुतासनः कृष्णभक्तिप्रदं सस्वत् वन्दे गोवर्धनं गिरिं सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिं सुरूपं स्वस्तिकासीनं सुनासाग्रं प्रत्यक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिं विश्वरूपं प्रजाधीशं वल्लवी वल्लभप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिं आनन्दकृत्सुराशीष कृतसंहारभोजनं महेन्द्रमदहन्तारं वन्दे गोवर्धनं गिरिं कृष्णलीलारसाविष्टं कृष्णात्मानं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिं गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्याम नन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य क्रतुर्विजयतेतराम् अथ श्रीदामोदराष्टकम् दामोदराय कृष्णाय करे वंशीधराय च उदरे दामवद्धाय बालकृष्णाय ते नमः उलूखलेन संबद्धा उदरेऽपि च वन्दनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये यमुलार्जुनयोत्पाट्य नलकूवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम् हृङ्गयञ्च समागच्छन् अङ्गणे यशोदाग्रतः पालायन् परं देवं दामोदरं नमाम्यहम् उलूखलोपयारोह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम् दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरिकं तं दामोदरं नमाम्यहम् दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकम् तेन तं संस्मरे नित्यं भवबन्धविमुक्तये यशोदायष्टिकां धृत्वा भीषयन्ती भयापहं भयभीताय कृष्णाय दामोदराय ते नमः दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धिं निर्मुक्ता यान्ति तं परमं पदम् अथ श्रीगोवर्धनाष्टकम् गुणातीतं परं ब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिं गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिं नानाजन्मकृतं पापं
दहेतूलं हुतासनः कृष्णभक्तिप्रदं सस्वद्वन्दे गोवर्धनं गिरिं सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिं सुरूपं स्वस्तिकासीनं सुनासाग्रं प्रतीक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिं विश्वरूपं प्रजाधीशं वल्लवी वल्लभप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुराशीष कृतसंहारभोजनं महेन्द्रमदहन्तारं वन्दे गोवर्धनं गिरिं कृष्णलीलारसाविष्टं कृष्णात्मानं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिं गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्याम नन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य कृतविजयतेतराम् अथ श्रीदामोदराष्टकम् दामोदराय कृष्णाय करे वंशीधराय च उदरे दामवद्धाय बालकृष्णाय ते नमः उलूखलेन संबद्धा उदरेऽपि च वन्दनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये यमुलार्जुनयोत्पाट्य नलपूवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम् हृङ्गयं च समागच्छन् अङ्गणे यशोदाग्रतः पालायन् परं देवं दामोदरं नमाम्यहम् उलूखलोपर्यारोह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम् दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरिकं तं दामोदरं नमाम्यहम् दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरे नित्यं भवबन्धविमुक्तये यशोदायष्टिकां धृत्वा भीषयन्ती भयापहं भयभीताय कृष्णाय दामोदराय ते नमः दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धं निर्मुक्ता यान्ति तं परमं पदम् अथ श्रीगोवर्धनाष्टकम् गुणातीतं परं ब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिं गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिं नानाजन्मकृतं पापं दहेतूलं हुतासनः कृष्णभक्तिप्रदं सस्वद्वन्दे गोवर्धनं गिरिं सदानन्दं सदा वन्द्यं
सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिं स्वरूपं स्वस्तिकासीनं सुनासाग्रं प्रत्यक्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिं विश्वरूपं प्रजाधीशं वल्लवी वल्लभप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुराशीष कृतसंहारभोजनं महेन्द्रमदहन्तारं वन्दे गोवर्धनं गिरिं कृष्णलीलारसाविष्टं कृष्णात्मानं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिं गोवर्धनाष्टकमिदं य पठेद् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्याम नन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य रथविजयतेतराम् अथ श्रीदामोदराष्टकम् दामोदराय कृष्णाय करे वंशीधराय च उदरे दामबद्धाय बालकृष्णाय ते नमः उलूखलेन संबद्धा उदरेऽपि च वन्दनम् मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये यमुलार्जुनयोत्पाट्य नलपूवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम् हृङ्गयं च समागच्छन् अङ्गणे यशोदाग्रतः पालायन् परं देवं दामोदरं नमाम्यहम् उलूखलोपयारोह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम् दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरिकं तं दामोदरं नमाम्यहम् दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकम् तेन तं संस्मरे नित्यं भवबन्धविमुक्तये यशोदायष्टिकां धृत्वा भीषयन्ती भयापहं भयभीताय कृष्णाय दामोदराय ते नमः दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धं निर्मुक्ता यान्ति तं परमं पदम् अथ श्रीगोवर्धनाष्टकम् गुणातीतं परं ब्रह्म व्यापकं भूधरेश्वरं गोकुलानन्ददातारं वन्दे गोवर्धनं गिरिं गोलोकाधिपतिं कृष्ण विग्रहं परमेश्वरं चतुष्पदार्थदं नित्यं वन्दे गोवर्धनं गिरिं नानाजन्मकृतं पापं दहेतूलं हुतासनः कृष्णभक्तिप्रदं सस्वद्वन्दे गोवर्धनं गिरिं सदानन्दं सदा वन्द्यं सदा सर्वार्थसाधनं साक्षिणं सकलाधारं वन्दे गोवर्धनं गिरिं स्वरूपं स्वस्तिकासीनं
सुनासाग्रं कृते क्षणं ध्यायन्तं कृष्ण कृष्णेति वन्दे गोवर्धनं गिरिं विश्वरूपं प्रजाधीशं वल्लवी वल्लभप्रियं विह्वलप्रियमात्मानं वन्दे गोवर्धनं गिरिम् आनन्दकृत्सुरासीस कृतसंहारभोजनं महेन्द्रमदहन्तारं वन्दे गोवर्धनं गिरिं कृष्णलीलारसाविष्टं कृष्णात्मानं कृपाकरं कृष्णानन्दप्रदं साक्षात् वन्दे गोवर्धनं गिरिं गोवर्धनाष्टकमिदं यः पठेत् भक्तिसंयुतः तन्नेत्रगोचरो याति कृष्णो गोवर्धनेश्वरः इदं श्रीमद्घनश्याम नन्दनस्य महात्मनः ज्ञानिनो ज्ञानिरामस्य क्रतुर्विजयतेतराम् अथ श्रीदामोदराष्टकम् दामोदराय कृष्णाय करे वंशीधराय च उदरे दामवद्धाय बालकृष्णाय ते नमः उलूखलेन संबद्धा उदरेऽपि च वन्दनं मुक्तिदाता स्वयं बद्ध अन्यान् लोकान् विमुक्तये यमुलार्जुनयोत्पाट्य नलपूवरमुक्तये मणिग्रीवाय मोक्षं च ददन्तं तं नमाम्यहम् हृङ्गयं च समागच्छन् अङ्गणे यशोदाग्रतः पालायन् परं देवं दामोदरं नमाम्यहम् उलूखलोपयारोह्य नवनीतं च भुञ्जयन् मर्कटान्नपि दत्तं तं बालकृष्णं नमाम्यहम् दधिभाण्डं खण्डयित्वा पलायित्वा गतोऽन्यतः नवनीतं चौरिकं तं दामोदरं नमाम्यहम् दामोदरेति नामस्तु लोकान्मुक्तिप्रदायकं तेन तं संस्मरे नित्यं भवबन्धविमुक्तये यशोदायष्टिकां धृत्वा भीषयन्ती भयापहं भयभीताय कृष्णाय दामोदराय ते नमः दामोदराष्टकं नित्यं ये पठन्ति नरा भुवि ते भवबन्धं निर्मुक्ता यान्ति तं परमं पदम्।